असारे संसारे निज भजन दूरे जडदिया भ्रमन्तं मामन्धं परम कृपया पातुमुचितम् मदन्यः को दीनस्तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनाम्नां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्या शिव मदपराधाच्च सकलाः प्रयत्ना कर्तव्यं मदवनमियं बन्धुसरणिः विरिञ्चिद्दीर्घायुर्भवतु भवता तत्परशिरा चतुष्कं संरक्षं सकलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया पाति शिवते कटाक्ष व्यापारः स्वयमपि च दीनावनपरः उपेक्षा नो चेत् किं न हरसि भवध्यान विमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैदात्रं न खलु सुवृत्तं पशुपते कदं वा विनिर्यत्नं करनखमुखेनैव लुलितम्।